दशकं 91 भक्तिमहत्त्वं श्रीकृष्णत्वत्पदोपासनम् अभयतमं बद्धमित्यार्थदृष्टेः मर्त्यास्यार्थस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत् त्वत्प्रणीतानिह भजनविधीन् आस्थितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहचित् देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्य समर्पयामि जात्यापीह श्वपाकस्त्वयि निहितमनः कर्मभागिन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनाः त्वत्पदाद्विप्रवर्यः भीतिर्नाम द्वितीयात् भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथा शक्तिबुद्ध्या निरुन्ध्याम् माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायाधिनाथं तं त्वां भक्त्या महत्या सततमनुभजन् ईशभीतिं विजह्याम् भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रिय इव जगति श्रीमतां सङ्गमेन तत्सङ्गो देव भूयात् मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैः भवति च सुदृढ भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तौ अधिकबहुमतेर्जन्मकर्माणि भूयो गायन् क्षेमाणि नामायपि तदुभयत प्रद्रुतं प्रद्रुतात्मा उद्यद्दाशः कदाचित् कुहचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रणृत्यन् अयि कुरु करुणां लोकबाह्यश्चरेयम् भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमतिः त्वन्मयान् यानमानी त्वत्सेवायां हि सिद्ध्येत् मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् क्षुत्रुडाद्यैः भवसरनिभवैः त्वन्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्त्वन्नकेन्दोः अधिकशिशिरितेन आत्मना सञ्चरेयम् भूतेष्वेषु त्वधैक्यस्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा
द्वित्सु भूयादुपेक्षा अर्चायां वा समर्चा कुतुकम् उरुतरश्रद्धया वर्धतां मे त्वत्संसेवी तथापि धृतमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाध्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावली विवशगतीन् दुःखजाली क्षिपन्ति त्वन्मायामाभिभून्माम् अयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत् यवददयि विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुष्वलमुदितविवेकोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकदाद्युद्भवद्भक्तिभूमा मायामेनां तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।